श्री यतिराजाय विवेकानंद सूरये सच्चित् सुख स्वरूपाय स्वामिने श्री गुरुभ्यो नमः। हरिः ओम्। स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। यथाग्नेर्दाहिका शक्ति रामकृष्णे स्थिता हिया सर्वविद्यास्वरूपान्तां शारदां प्रणमाम्यहम्। नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे। आचार्याः प्रणम्यन्ते। नमो नमः। प्रारभ्यते वा? आम्। तत्र विगतदिवसे एतत् प्रतिपादितमासीत् यत् अभेदान्वयबोधः यत्र भवति तत्र का अपेक्षा विद्यते। तत्र नियमद्वयं प्रतिपादितमासीत्। एकः नियमो भवति स्वसमानविभक्तिकपदोपस्थाप्य अथ च स्वाव्यवहित पूर्ववर्ती पदोपस्थाप्य। किं वा स्वसमान विभक्तिक पदोपस्थाप्य अर्थः भवेत् तस्य अभेदः संसर्ग मर्यादया भासते, अथवा स्वाव्यवहित पूर्ववर्ती पदोपस्थाप्य भवेत् तर्हि तस्य अभेदः संसर्ग मर्यादया भासते इति गदाधर भट्टाचार्येण प्रतिपादितम्। तत्र इदमपि प्रतिपादितं यत् स्वसमान विभक्तिकत्वं किं भवति। स्वप्रकृतिक विभक्ति सजातीय विभक्तिकत्वं स्वसमान विभक्तिकत्वम् इति आह गदाधर भट्टाचार्यः। पुनश्च स्वसमान विभक्तिकत सजातीयत्वं केन रूपेण ग्राह्यं साजात्यं केन रूपेण ग्राह्यम् इत्यपि प्रतिपादितं यत् साजात्यं विभक्ति विभाजक प्रथमात्वादिना ग्राह्यम्। अतएव विभक्ति विभाजक प्रथमात्वादिना साजात्य ग्रहणात् वेदाः प्रमाणं शतं ब्राह्मणाः इत्यादिषु स्थलेषु अभेदान्वय बोधे काचित् समस्या न भवति इति ग्रन्थकृता पूर्वं प्रतिपादितम्। इदानीं तावत् तत्रैव प्रश्नः समुपस्थाप्यते। कोऽयं प्रश्नः? गदाधरः वदति, ननु विंशत्याद्यासदैकत्वे इत्यनुशासनात् शतं ब्राह्मणाः इत्यादेः साधुत्वेपि वेदाः प्रमाणम् इत्यादयः कथं प्रयोगाः? तत्र प्रश्नः अयं भवति यत् विंशत्याद्यासदैकत्वे इति अनुशासनमस्ति। एतादृश अनुशासन बलात् शतं ब्राह्मणाः इति वाक्यं यत् प्रयोज्यते तत् साधु भवति, तत्र समस्या नास्ति। यतोहि इदं प्रोक्तमस्ति विंशत्याद्याः सदा एकत्वे प्रयुज्यन्ते। यथा 20 बालकाः, 100 ब्राह्मणाः, 30 बालिकाः। तर्हि अनया रीत्या सर्वत्र विंशत्याद्याः सदैकत्वे इति अनुशासनमस्ति। अनुशासनबलात् विंशत्यादिपदानां
एकवचनत्वं सुसंगतं भवति, विशेष्यवाचक पद समानवचनकत्वम् आवश्यकं न भवति। परन्तु वेदाः प्रमाणम् इत्यस्य साधुता कथं स्यात्? कुतः? यतो हि एकः नियमः विद्यते। असति विशेषानुशासने विशेष्य विशेषणवाचक पदयोः समानवचनकत्व नियमः। कः अभिप्रायः अस्य नियमस्य? अस्य नियमस्यायम् अभिप्रायो भवति यत् यदि किंचित् विशेषानुशासनं नास्ति तदा विशेष्य विशेषणवाचक पदयोः समानवचनकत्वमेव भविष्यति। तयोः समानवचनकत्वम् आवश्यकं भवति। तर्हि पश्यतु, शतं ब्राह्मणाः इत्यत्र विशेषानुशासनं विद्यते। इदं तत्र अनुशासनमस्ति यत् विंशत्याद्याः सदैकत्वे। परन्तु वेदाः प्रमाणम् इत्यत्र किंचित् तादृशम् अनुशासनं नास्ति। तादृशानुशासनाभावेपि वेदाः प्रमाणम् इत्यस्य साधुता कथं भवेत् इति प्रश्नः समुपस्थितः। तदेवाह ग्रन्थकारः ननु विंशत्याद्याः सदैकत्वे इत्यनुशासनात् शतं ब्राह्मणाः इत्यादेः साधुत्वेपि, अर्थात् विंशत्याद्याः सदैकत्वे इत्यनुशासन बलात् विंशत्यादिपदानां समानवचनकत्वम् आवश्यकं न भवति इत्यस्माद्धेतोः शतं ब्राह्मणाः इत्यादीनां प्रयोगानां साधुत्वं भवति। काचित् समस्या तत्र नास्ति। परन्तु वेदाः प्रमाणम् इत्यस्य साधुत्वं कथं भवेत्? यतो हि वेदाः प्रमाणम् इत्याकारकस्य वाक्यस्य साधुता विधायकं किमपि अनुशासनं नोपलभ्यते। तदेव विशेष्य विशेषणवाचक पदयोः असति विशेषानुशासने समानवचनकत्व नियमात्। यदि विशेषानुशासने असत्यपि समानवचनकत्व नियमः नैव स्वीकृतः स्यात्, तर्हि यथा वेदाः प्रमाणम् इत्याकारकस्य वाक्यस्य साधुता भवति, प्रमाणता भवति, तथैव घटाः नीलः इत्याकारकस्यापि वाक्यस्य साधुता कथं न स्यात्? द्वयोः समाना स्थितिः विद्यते। वेदा प्रमाणम् इत्यत्र वेदपदं विशेष्यवाचकं बहुवचनान्तं, तस्य विशेषणवाचकं पदमस्ति प्रमाणपदं, तत्तु एकवचनान्तम्। यदि वेदाः प्रमाणम् इत्यस्य साधुता स्वीक्रियते तर्हि घटाः नीलः इत्यस्यापि साधुता कुतो न स्वीक्रियते? कुतो न स्वीक्रियेत? यतो हि द्वयोः प्रयोगयोः तुल्ययोगक्षेमता विद्यते। यदि वेदाः प्रमाणम् इति वाक्यं साधु अस्ति तर्हि घटाः नीलः इति वाक्यमपि साधु एव भवेत्। तदा अन्यथा घटानीलः इत्यादेरपि साधुता प्रसंगात्। यदि भवान् अत्र कश्चन पूर्वपक्षी एवं समाधातुम् इच्छति, भो समानवचनकत्व नियमः तत्रैव प्रवर्तते यत्र समानलिङ्गकत्वमपि स्यात्। यत्र तु समानलिङ्गकत्वं नास्ति तत्र समानवचनकत्व नियमः न प्रवर्तते। तेन किं भवति? घटाः नीलः इत्यत्र साधुता न भवति। घटपदस्य पुल्लिङ्गता, नीलपदस्यापि पुल्लिङ्गता, घटविशेषणीभूतस्य नीलपदस्यापि पुल्लिङ्गता, द्वयोरपि पुल्लिङ्गता अस्ति। अतएव समानलिङ्गकत्वात् समानवचनकत्वमपि आवश्यकम्।
यत्र तु समानलिङ्गकत्वं नास्ति तत्र समानवचनकत्व नियमोऽपि न प्रवर्तते। तथा हि वेदाः प्रमाणम् इत्यत्र वेदपदस्य पुल्लिङ्गता, प्रमाणपदस्य तु नपुंसकलिङ्गता। यदि वेदपदस्य पुल्लिङ्गता प्रमाणपदस्य नपुंसकलिङ्गता विद्यते तर्हि अत्र समानवचनकत्वनियमः न प्रवर्तते। अतएव वेदाः प्रमाणम् इत्यस्य साधुता भवति। अथ च तत्र स्वातन्त्र्यमस्ति। तत्र पूर्वपक्षी एवं वदति, भो समानलिङ्गकत्वस्थले समानलिङ्गकस्थले स्वातन्त्र्यं नास्ति। तत्र तु सर्वदापि समानवचनकत्वमेव आवश्यकम्। असमानलिङ्गकस्थले तु स्वातन्त्र्यं विद्यते। तत्र कदाचित् समानवचनकत्वमपि भवितुमर्हति, कदाचित् तु असमानवचनकत्वमपि भवितुमर्हति। तथा हि प्रत्यक्षानुमानोपमान शब्दाः प्रमाणानि इति रीत्या क्षणं तिष्ठतु आगच्छम्। एवमाह यत् असमानलिङ्गकस्थले तादृशः नियमः नास्ति। कदाचित् समानवचनकत्वमपि भवितुमर्हति, कदाचित् असमानवचनकत्वमपि भवितुमर्हति। अतएव वेदाः प्रमाणम् इत्यस्यापि साधुता भवति। अथ च प्रत्यक्षानुमानोपमान शब्दाः प्रमाणानि इत्यस्यापि साधुता भवति। को भेदः द्वयोः? वेदाः प्रमाणम् इत्यत्र विशेष्य विशेषणवाचकपदयोः समानवचनकत्वं नास्ति। प्रत्यक्षानुमानोपमान शब्दाः प्रमाणानि इत्यत्र तु विशेष्य विशेषणवाचकपदयोः समानवचनकत्वं विद्यते। तत्र प्रत्यक्षानुमानोपमान शब्दाः प्रमाणानि इत्यत्र विशेष्यवाचकपदं भवति। प्रत्यक्षानुमानोपमान शब्दाः तस्य बहुवचनान्तः। तथैव प्रमाणानि इत्यस्यापि बहुवचनान्तः। वेदाः प्रमाणम् इत्यत्र विशेष्यवाचकपदस्य वेदपदस्य बहुवचनान्तः, परन्तु प्रमाणपदस्य एकवचनान्तः। तर्हि अनया दिशा द्वयोरपि साधुता निर्वहति। यतो हि अत्र पूर्वपक्षी एवं वदति यत् असमानलिङ्गकस्थले समानवचनकत्वनियमः न प्रवर्तते। अतएव कस्य वचनस्य प्रयोगः कर्तव्यः? अत्र वक्तुरिच्छायाः एव स्वातन्त्र्यं। यथा वक्तुः इच्छा भवति, यथा वक्ता इच्छति तदनुसारमेव स प्रयोक्तुमर्हति। कदाचित् सः विशेष्य विशेषणवाचकपदयोः समानवचनकत्वमपि प्रयोक्तुमर्हति, असमानवचनकत्वमपि प्रयोक्तुमर्हति इति यदि प्रोच्यते चेत् तर्हि गदाधरः वदति समानलिङ्गकस्थले तथा नियमोपगमेन वेदा प्रमाणम् इत्यादेः साधुत्वोपपादनेऽपि। गदाधरः वदति, भोः भवद्भिः यत् समाधानं प्रदत्तं तत्समाधानं वेदाः प्रमाणम् इति वाक्यस्य साधुता निर्वाहाय अलं भवति। तेन समाधानेन वेदाः प्रमाणम् इति वाक्यस्य साधुता निर्वाहः संभवति। परन्तु केवलम् एतदेव नास्ति, अन्यत्रापि तावद् असमानवचनकः प्रयोगः उपलभ्यते। कथम् उपलभ्यते? तथा च काव्यप्रकाशे एका कारिका भवति, इति हेतुस्तदुद्भवे शक्तिर्निपुणताभ्यास लोकशास्त्राद्यवेक्षणात्। तत्र प्रश्नः तत्र एवं समागतः भवति, कवित्वशक्तिः कथम् आयाति, कवित्वं प्रति किं कारणं भवति? तत्र
काचित् शक्तिर्भवति, स्वाभाविकी शक्तिः। कदाचित् शक्तिरस्ति परन्तु अभ्यासः नास्ति, तर्हि सम्यक् काव्यं नोद्भवति। अथ च लोकशास्त्राद्यवेक्षणमपि यदा भवति तदा सामर्थ्यं स्फुटं भवति। तत्र एतेषां त्रयाणां समुदितानां हेतुत्वं प्रतिपाद्यते। अर्थात एकैकशः एतेषां त्रयाणां त्रिणारणिमणिन्यायेन कारणत्वं न भवति। यथा दाहं प्रति कुत्रचित् तृणस्य कारणता, कुत्रचित् अरणेः कारणता, कुत्रचित् तु सूर्यकान्तमणेः कारणता भवति। एतेषां त्रयाणां समवायः अपेक्षितो न भवति। एकैकशः अपि एतेषां त्रयाणां कारणत्वं भवति। तृणमपि केवलं दाहाय अलं भवति, कदाचित् अरणिरपि दाहाय अलं भवति, कदाचित् तु मणिरेव दाहाय अलं भवति। परन्तु कवित्व सामर्थ्यार्थं, कवित्व परिपाकार्थं केवलं शक्तिरेव अलं न भवति, अपितु तत्र अभ्यासोऽपि अपेक्षितः भवति। पुनश्च लोकशास्त्राद्यवेक्षणमपि अपेक्षितं भवति। तर्हि एतेषां त्रयाणां समुदितानां हेतुत्वं भवति इति व्याख्याकारः तत्र प्रतिपादितवान्। व्याख्यायां तत्र प्रोच्यते त्रयः समुदिताः हेतुः, त्रयः समुदिताः हेतुः। तत्र पश्यतु, त्रयः समुदिताः हेतुः इति प्रोक्तम्। हेतुपदमपि पुल्लिङ्गपदम्, त्रयः समुदिताः इत्यपि पुल्लिङ्गपदम्। तर्हि विशेष्य विशेषणवाचकपदयोः समानलिङ्गकत्वम् अत्र विद्यते। परन्तु सत्यपि समानलिङ्गकत्वे, यद्यपि समानलिङ्गकत्वं तत्र विद्यते, परन्तु समानलिङ्गकत्वे सत्यपि अत्र विशेष्य विशेषणवाचकपदयोः समानवचनकत्वं नास्ति। भवद्भिस्तु एवं प्रतिपादितं यत् असमानलिङ्गकस्थले असमानवचनकत्वं भवितुमर्हति, परन्तु समानलिङ्गकस्थले असमानवचनकत्वं न भवितुमर्हति। समानलिङ्गकस्थले तु सर्वथापि समानवचनकत्वमेव आवश्यकं भवति। तर्हि अनया रीत्या यदि प्रश्नः समुपस्थितः स्यात् तर्हि तस्य प्रश्नस्य किं समाधानं? भवदुक्तरीत्या तु अस्य प्रश्नस्य समाधानं नैव शक्यं। तदेवाह समानलिङ्गकस्थले तथा नियमोपगमेन वेदा प्रमाणम् इत्यादेः साधुत्वोपपादनेपि, अर्थात् समानलिङ्गकस्थले समानवचनकत्वं भवति इति नियमस्वीकारे वेदा प्रमाणम् इत्यस्य कथञ्चित् साधुता निर्वहति। परन्तु इति हेतुस्तदुद्भवे इति कारिकायाः या व्याख्या प्रतिपादिता विद्यते तस्यां व्याख्यायाम् एवं प्रोक्तमस्ति त्रयः समुदिताः हेतुः। तर्हि त्रयः समुदिताः हेतुः इत्यस्य संगतिः कथं भवेत्? त्रयः समुदिताः इति बहुवचनान्तं, हेतुरिति एकवचनान्तं, तर्हि विशेष्य विशेषणवाचकपदयोः समानवचनकत्वम् अत्र आवश्यकं भवदुक्तरीत्यापि। यतोहि भवद्भिः एवं प्रतिपादितं यत् समानलिङ्गकस्थले समानवचनकत्वम् आवश्यकम् एव भवति। अत्र तु समानलिङ्गकत्वमेव,
अर्थात समानलिङ्गकस्थलमिदं भवति। समानलिङ्गकत्वाद् अत्र समानवचनकत्वम् अत्यन्तमावश्यकं भवति। समानवचनकत्वं नास्ति, अत एव अस्य साधुता नैव निर्वहति। तर्हि किं करणीयं, किं कर्तव्यम्? अस्य किमपि समाधानम् अन्वेषणीयम्। पुनश्च न केवलम् एतदेव, अपितु एका अपरापि समस्या समागच्छति। केयम् अपरा समस्या समागच्छति? तदाह यदि भवदुक्तरीत्या असमानलिङ्गकस्थले असमानवचनकत्वं सङ्गतम् अस्ति, तर्हि सामान्यतया सर्वत्रापि विशेषणवाचकपदोत्तरम् एकवचनमेव प्रयोक्तव्यम्। यतो हि नियमः अस्ति एकवचनम् उत्सर्गतः करिष्यते, तर्हि एकवचनम् उत्सर्गतः करिष्यते इति नियमवशात् सर्वत्रापि एकवचनमेव विशेषणवाचकपदोत्तरं करणीयम्। काचित् समस्या तत्र नास्ति। तदेवाह एवम् असमानलिङ्गकस्थले विशेष्यवाचकपदा समानवचनस्यापि विशेषणपदस्य साधुत्वे भवता एवं प्रतिपादितं यत् असमानलिङ्गकस्थले विशेष्यवाचकपदा समानवचनकमपि विशेषणवाचकपदं साधु भवति। अतएव वेदा प्रमाणम् इत्यस्य साधुता भवति। तर्हि सर्वत्रापि असमानलिङ्गकस्थले विशेषणवाचकपदोत्तरम् एकवचनमेव प्रयोक्तव्यम्। तत्र सर्वत्र समानवचनकत्वं न प्रयोक्तव्यम्, असमानवचनकत्वमेव प्रयोक्तव्यम्। एकवचनम् उत्सर्गतः करिष्यते इति नियमवशात् यथा वेदाः प्रमाणम् इति प्रयुज्यते, तथैव प्रत्यक्षानुमानोपमान शब्दाः प्रमाणमिति प्रयोक्तव्यम्। तत्र प्रत्यक्षानुमानोपमान शब्दाः प्रमाणमिति प्रयोक्तव्यं, न तु प्रत्यक्षानुमानोपमान शब्दाः प्रमाणानि इति। तर्हि यदि एवं भवति चेत् तर्हि एवमाह यथा वेदाः प्रमाणम् इत्यस्य साधुता भवति, तथैव प्रत्यक्षानुमानोपमान शब्दाः प्रमाणम् इति प्रयोक्तव्यम्। तत्र प्रत्यक्षानुमानोपमान शब्दाः प्रमाणानि इति कथञ्चिदपि न प्रयोक्तव्यम्। यतो हि एकः नियमः विद्यते यत् एकवचनम् उत्सर्गतः करिष्यते। तर्हि यदि एकवचनम् उत्सर्गतः क्रियते तर्हि सर्वत्रापि एकवचनमेव प्रयोक्तव्यम्, विशेषणवाचकपदोत्तरम्। न कदाचिदपि विशेषणवाचकपदोत्तरं बहुवचनं प्रयोक्तव्यं, यतो हि विशेष्यवाचकपद समानवचनकत्वम् आवश्यकं नास्ति भवदुक्तरीत्या। अत्र तु वक्तुः इच्छायाः एव स्वातन्त्र्यं। तर्हि एकवचनम् उत्सर्गतः करिष्यते इति नियमवशात् सर्वत्रापि एकवचनमेव प्रयोक्तव्यं स्यात्। का समस्या? काचिदपि समस्या तत्र न प्रतीयते। तदेवाह एवं असमानलिङ्गकस्थले विशेष्यवाचकपदा समानवचनस्यापि विशेषणपदस्य साधुत्वे तादृशस्थले औत्सर्गिकम् एकवचनमेव सर्वत्र विशेषणपदानन्तरं प्रयोक्तुमुचितमिति। प्रत्यक्षानुमानोपमान शब्दाः प्रमाणानि, अथ च पितरो देवताः। पितरो देवताः इति प्रयुज्यते। तत्र पितृपदं पुल्लिङ्गं पदं, देवतापदं स्त्रीलिङ्गपदं। तत्र पितरो देवताः इत्यत्र पितरः इति बहुवचनं प्रयुज्यते, देवताः इत्यपि बहुवचनं प्रयुज्यते। अत्रापि पितरः देवता इति प्रयोक्तव्यं, न तु पितरो देवताः इति। यतो हि एकवचनम् उत्सर्गतः करिष्यते इति नियमः विद्यते।
अतएव सर्वत्रापि विशेषणवाचक पदोत्तरम् एकवचनमेव प्रयोक्तव्यम्, न तु बहुवचनम्। बहुवचनं तु तदानीमेव संगतं स्यात् यदि कथंचित् कयाचित् रीत्या विशेषणवाचक पद समानवचनकत्वम् अपेक्षितं भवेत्, परन्तु नैवमस्ति। अतएव यथा वेदा प्रमाणम् इत्यस्य साधुता तथैव प्रत्यक्षानुमानोपमान शब्दाः प्रमाणम् इत्यस्यापि साधुता भवेत्। तथैव च पितरो देवता इत्यस्यापि साधुता भवेत्। तत्र बहुवचनं प्रयोक्तव्यं न स्यात् इति समस्या अनया रीत्या गदाधर भट्टाचार्येण प्रश्नः समुपस्थापितः। इदानीं तावत् अस्य प्रश्नस्य समाधानं वक्तुम् आरभते। वदति मैवं तथा च एवं नास्ति, अर्थात एवं कश्चन नियमः नास्ति यथा भवान् वदति, अर्थात इदं तावत् समाधानं न भवति। समाधानं तद्भवति यत् इदानीम् उच्यते। इदानीं यत् समाधानं प्रतिपाद्यते तत् समाधानं भवति। किं तत् समाधानं? यत्र विशेष्यवाचक पदोत्तर विभक्ति तात्पर्य विषय संख्या विरुद्ध संख्यायाः अविवक्षितत्वं तत्र विशेष्य विशेषणवाचक पदयोः समानवचनकत्व नियमः। तत्र एकं नियममाह गदाधरः। कस्तावदयं नियमः? यत्र विशेष्यवाचक पदोत्तर विभक्ति तात्पर्य विषय संख्या विरुद्ध संख्यायाः अविवक्षितत्वं तत्र समानवचनकत्व नियमः प्रवर्तते। यत्र तु विशेष्यवाचक पदोत्तर विभक्ति तात्पर्य विषय संख्या विरुद्ध संख्यायाः विशेषणवाचक पदोत्तर विभक्त्या विवक्षितत्वम् अस्ति, तत्र समानवचनकत्व नियमः न प्रवर्तते। अयम् अभिप्रायः। यत्र तावत् समानवचनकत्वं भवति तत्र विशेषणवाचक पदोत्तरं या विभक्तिः भवति तस्याः विभक्तेः कश्चन विशिष्टः अर्थः न भवति। सा विभक्तिस्तु पदसाधुत्वार्थिका एव भवति, परन्तु यदि कुत्रचित् तथा अभिप्रायः अस्ति यत्र विशेषणवाचक पदोत्तर विभक्त्या किंचित प्रतिपादनीयम् अस्ति, किंचित बोधनीयम् अस्ति, काचित् संख्या बोधनीया अस्ति, सा च संख्या विशेष्यवाचक विभक्ति तात्पर्य विषय संख्या विरुद्धा अस्ति चेत् तदानीं तस्यां परिस्थितौ असमान वचनकोऽपि प्रयोगः साधु भवति। तथा च पश्यतु, नीलो घटः इत्यत्र घटपदं विशेष्यवाचकं पदम्, घटपदोत्तर तात्पर्य विषयीभूता संख्या एकत्व संख्या, एकत्व संख्या विरुद्ध संख्या भवति द्वित्व संख्या बहुत्व संख्या। तर्हि द्वित्व संख्यायाः बहुत्व संख्यायाश्च नीलपदोत्तर विभक्त्या विवक्षा नास्ति। अतएव तत्र समानवचनकः वचनकत्वम् एव आवश्यकं भवति, समानवचनकत्व नियमः प्रवर्तते। तथैव यदा उच्यते घटाः नीलाः तत्रापि एतादृशी एव स्थितिः। यतो हि तत्र विशेषवाचकं पदं घटपदं तदुत्तर विभक्ति जस विभक्तेः तात्पर्य विषयीभूता संख्या बहुत्व संख्या, बहुत्व संख्या विरुद्ध संख्या भवति एकत्व संख्या द्वित्व संख्या वा। तत्र द्वित्व संख्यायाः एकत्व संख्यायाः वा नीलपदोत्तर विभक्त्या विवक्षा नास्ति, अतएव विवक्षा न भवितुमर्हति। अतएव घटाः नीलाः इत्यस्यैव साधुता भवति, न तु घटाः नीलः इत्यस्य।
तथैव प्रत्यक्षानुमानोपमान शब्दाः प्रमाणानि इत्यत्रापि प्रत्यक्षानुमानोपमान शब्दाः प्रमाणानि इत्यत्र प्रत्यक्षानुमानोपमान शब्द पदोत्तरं या जस विभक्तिः तस्याः जस विभक्तेः तात्पर्य विषयीभूता संख्या बहुत्व संख्या तस्याः विरुद्ध संख्या भवति। एकत्व संख्या द्वित्व संख्या वा तत्र द्वित्व संख्यायाः एकत्व संख्यायाः वा प्रमाण पदोत्तर विभक्त्या विवक्षा नास्ति। अतएव प्रत्यक्षानुमानोपमान शब्दाः प्रमाणानि इति सम्यक् भवति साधु भवति। वेदाः प्रमाणम् इत्यत्र तु समस्या स्थितिः भिन्ना विद्यते, परिस्थितिर्भिन्ना विद्यते। कथं परिस्थितिर्भिन्ना विद्यते? अत्र तु विशेष्यवाचक पदोत्तर विभक्ति तात्पर्य विषयीभूत संख्या विरुद्ध संख्यायाः विशेषणवाचक पदोत्तर विभक्त्या विवक्षितत्वमस्ति। अयम् अभिप्रायः अत्र वेदाः प्रमाणम् इति यदा कश्चन वदति तर्हि एतादृश कथनस्य किमपि विशिष्टं प्रयोजनं भवति, किमपि विशिष्टम् उद्देश्यं भवति। यदि वेदाः प्रमाणानि इति प्रोच्यते तर्हि तद् विशिष्टम् उद्देश्यं परिपूर्णं न भवति। किं तदस्ति विशिष्टम् उद्देश्यं? गदाधरः वदति यत् चतुष्वपि वेदेषु विद्यमानं यत् प्रमाणत्वम् अस्ति तत् प्रमाणत्वम् एकमस्ति। तर्हि चतुषु वेदेषु विद्यमानं यत् प्रमाणत्वं तत् प्रमाणत्वम् एकमस्ति इति बोधयितुं प्रमाणपदोत्तरं प्रथमा विभक्तिर्विहिता। तथा च किं भवति? विशेष्यवाचक पदोत्तर विभक्ति तात्पर्य विषयीभूता संख्या बहुत्व संख्या तस्याः विरुद्धा संख्या एकत्व संख्या तस्याः एकत्व संख्यायाः विवक्षा विद्यते। ताम् एकत्व संख्यां बोधयितुम् इच्छति वक्ता। अतएव विवक्षितत्वात् तत्र विवक्षा तथा विद्यते। अतएव वेदः प्रमाणम् इत्यस्य साधुता निर्वहति। अवगतं वा? तत्र अनया रीत्या तत्र एकत्वं बोधयितुम् इच्छा विद्यते। तच्च एकत्वं प्रमाणेनान्वेति अपि तु प्रमितिकरणत्वे अन्वेति। प्रमितिकरणत्वे अन्वेति प्रमाकरणत्वे अन्वेति। अतएव प्रमाकरणत्वस्य एकत्वं बोधयितुं वेदा प्रमाणम् इति प्रयुक्तमस्ति। अतएव वेदा प्रमाणम् इत्यस्य साधुता निर्वहति। तदेव समानवचनकत्व नियमः। अतएव पुरूरव माद्रवसौ विश्वे देवाः इत्यादौ द्वित्वविशिष्टयोः पुरूरवो माद्रवः प्रभृत्योर्विशेषणतया विवक्षितत्वात् तद्वचनवाचकस्य द्विवचनान्तता। तत्र एकम् अपरमपि साक्ष्यं स्वकथन समर्थनाय गदाधरः आनीतवान्। सः वदति एकं वाक्यं भवति पुरूरवो माद्रवसौ विश्वे देवाः। तर्हि विश्वे देवाः इति बहुवचनान्तं पदम्। विश्वे देवाः इति बहुवचनान्तं पदम् इत्यस्य विश्वे देवाः बहुवचनान्तं। तत्र विश्वे देव पदोत्तरं या विभक्तिः जस विभक्ति तात्पर्य विषयीभूता संख्या बहुत्व संख्या विरुद्ध संख्या भवति। पुरूरव माद्रवः प्रभृति पुरूरवस् माद्रवस् एतौ द्वौ विश्वे देवाः
भवतः इति अभिप्रायः। एतौ द्वौ विश्वे देवाः भवतः। तर्हि विश्वे देवाः इति विशेष्यवाचकं पदम्। तत्र पुरोरवो माद्रवसौ विश्वे देवाः इति रीत्या विश्वे देवाः बहुवचनान्तं यद्यपि अस्ति, परन्तु तत्र विशेषणतया पुरोरवस् माद्रवस् प्रभृत्योः विश्वे देवत्वं बोधनीयम्। तर्हि द्वित्वविशिष्टयोः पुरूरवो माद्रवः प्रभृत्योर्विशेषणतया विवक्षितत्वात् विश्वे देव विशेषणत्वेन द्वित्वविशिष्टयोः पुरूरव रव माद्रवः प्रभृत्योः विवक्षा तत्र विद्यते। अतएव वेदेषु एवं प्रोच्यते पुरूरवो माद्रवः माद्रवसौ विश्वे देवाः। तर्हि अत्र विश्वे देवाः इति विशेष्यवाचकपदस्य बहुवचनान्तत्वेपि तद्विशेषणीभूतस्य पुरूरव माद्रवसोः द्विवचनान्तता भवति। तत्र पुरूरव माद्रवसोः इत्यस्य द्विवचनान्तता भवति, बहुवचनान्तता न भवति। तत्र किं कारणं? तत्र कारणमिदमेव विद्यते यत् विशेष्यवाचकपदोत्तरं या विभक्तिः जस विभक्ति तात्पर्य विषयीभूता संख्या बहुत्व संख्या, बहुत्व संख्या विरुद्ध संख्या भवति एकत्व संख्या द्वित्व संख्या वा, तर्हि एकत्व संख्या द्वित्व संख्या वा तथा भवति। तत्र एकत्व संख्यायाः द्वित्व संख्यायाः वा तत्र विवक्षितत्वम् अस्ति न वा इति विचारणीयम्। तर्हि द्वित्व संख्यायाः विवक्षितत्वम् अस्ति विशेषणवाचक पदोत्तर विभक्त्या। अतएव पुरोरवो माद्रवसौ विश्वे देवाः इति वाक्यस्य साधुता निर्वाहति। पुनरपि आह वेदाः प्रमाणम् इत्यस्य कथं साधुता निर्वहति? तदाह वेदाः प्रमाणम् इत्यत्र च आचार्यः अत्रैव कश्चित् प्रश्नः अस्ति। अस्तु। टीकायाम् एवम् उक्तमस्ति यत् दुत्वविशिष्टयोः पुरूरव माद्रवसोः बहुत्वविशिष्टैः विश्वदेवैः सह कथम् अभेदान्वयः? अन्यथा द्वौ बहवः इति प्रयोगापत्तिः तत् न ज्ञातं मया। तत्र द्वौ बहवः इति प्रयोगापत्तिः वस्तुतः किम् उच्यते? विश्वे देवाः इति बहुवचनान्त। तर्हि विश्वे देवाः के विश्वे देवाः? के विश्वे देवाः? पुरोरवो माद्रवसौ विश्वे देवाः। अर्थात यद्यपि पुरोरवस् माद्रवसौ एतौ द्वौ एव, परन्तु एतौ द्वौ एव विश्वे देव पदवाच्यौ भवतः। तत्र विश्वे देवाः इति संकल्पादिषु प्रयुज्यते। यदा किमपि आहुत्यादि प्रदानं भवति तत्र विश्वे देवाः इति प्रयुज्यते। परन्तु के तावद् विश्वे देवाः? पुरोरवो माद्रवसौ एव विश्वे देवाः। अर्थात् एतद् द्विभिन्नाः केचन विश्वे देवाः न भवन्ति। कश्चित् अन्यः तादृशः नास्ति यः विश्वे देवः भवेत्। तर्हि एतद् द्योतयितुम् अत्र एवं प्रतिपादितमस्ति। द्वौ बहवः इत्यत्र तु बहवः इत्यत्र बहुत्ववैशिष्ट्यं, बहुत्वविशिष्टस्य द्वित्वम् अपेक्षते। बहुत्वविशिष्टस्य द्वित्वं बहवः द्वौ। तर्हि बहवः द्वौ इति यदा प्रोच्यते तत्र तु सुस्पष्टं विरोधः समागच्छति। परन्तु विश्वे देवाः द्वौ इति अयम् अभिप्रायः। अयम् अभिप्रायः भवति यत् विश्वे देवाः इति बहुवचनान्तं प्रयुज्यते,
परन्तु तेषां द्वित्वेपि बहुवचनान्तप्रयोगः भवति। अत एव पुरोरवमाद्रवसौ विश्वे देवाः इति प्रयोगः सम्यक् भवति। अवगतं वा? तद् तद् अवगतम्। अत्र एते वदन्ति किञ्चित् कस्यां पठामि वा? व्याख्यायाम् एवमस्ति? दीपिकायां दीपिकायां। तर्हि किं वदति सः? ते वदन्ति तथा च दुत्व विशिष्ट पुरूरव आद्रवो अभिन्नाः बहुत्व विशिष्ट विश्वे देवाः इति बोधः। न च बहुत्व विशिष्टेषु विश्वे देवेषु दुत्व विशिष्टयोः पुरूरव आद्रवसोः अन्वये द्वौ बहवः इति प्रयोगापत्तिरिति वाच्यम्। विशेषणतया परंपरया विशेषणतया इत्यर्थात्। परंपरा च स्वघटित समुदायत्ववद् अभेदः एव। तत्र उच्यते द्वौ बहवः, तत्र द्वित्वविशिष्टौ एतौ भवतः। द्वित्वविशिष्टौ एतौ भवतः। तर्हि द्वित्वविशिष्टौ एतौ यौ भवतः तौ एव बहुत्वविशिष्ट विश्वे देवौ भवतः इति अभिप्रायः। इति द्योतयितुम् एवं तत्र आह। अस्तु। तदेव उच्यते पुरोरवमाद्रवः प्रवृत्त्योर्विशेषणतया विवक्षितत्वात् तद्वाचकस्य द्विवचनान्तता भवति। वेदाः प्रमाणम् इत्यत्र का स्थितिः? तत्र का परिस्थितिर्भवति? कथं वेदाः प्रमाणम् इत्यस्य साधुता भवति तद् वदति ग्रन्थकारः। वेदाः प्रमाणम् इत्यत्र च विशेषणपदोत्तरविभक्त्या विशेषणपदोत्तरं या विभक्तिः अर्थात् प्रमाणपदोत्तरं या विभक्तिः एकवचनं विद्यते तेन एकवचनेन बहुत्वविरुद्धम् एकत्वं विवक्षितं भवति। तेन बहुत्वविरुद्धम् एकत्वं विवक्षितं भवति। तर्हि एकत्वस्य कुत्र अन्वयः स्यात्? एकत्वस्य कुत्र अन्वयः भवेत्? यतोहि वेदे तु एकत्वस्य अन्वयः नैव कर्तुं शक्यः। वेदानां चतुर्विधत्वात्, वेदानां चतुष्ट्वात्। तर्हि वेदेषु एकत्वस्य अन्वयः न संभवति। तर्हि कुत्र एकत्वान्वयः स्यात्? तत्र उच्यते तच्च प्रकृत्यर्थतावच्छेदके प्रमितिकरणत्वे अन्वेति। तर्हि प्रकृत्यर्थतावच्छेदकं प्रकृतिः भवति प्रमाण इति। प्रमाणपदं प्रकृतिः भवति। तस्य प्रकृतिः सुपदस्य प्रकृतिः। तस्य प्रकृत्यर्थः भवति प्रमाकरणं। प्रकृत्यर्थतावच्छेदकं किं भवति? प्रमितिकरणत्वं। तस्मिन् प्रमितिकरणत्वे तदन्वेति। तस्मिन् प्रमितिकरणत्वे तत् अन्वेति। किम् अन्वेति? तस्मिन् प्रमितिकरणत्वे प्रकृत्यर्थतावच्छेदके एकत्वम् अन्वेति। तत्र कः अर्थः समागच्छति? तत्र अयम् अर्थः समागच्छति यत् सकल वेदनिष्ठं प्रमितिकरणत्वम् एकमेव। सकल वेदनिष्ठं प्रमितिकरणत्वम् एकमेव इति बोधयितुं वेदा प्रमाणम् इति वाक्यं प्रयुक्तमस्ति। तदेव उच्यते शाब्द प्रमाकरणत्वं च शब्दत्वावच्छिन्नं यावत् शब्दनिष्ठम् एकमेव इति न अयोग्यता। तर्हि शाब्द प्रमाकरणत्वं कुत्र भवति? शब्दे भवति। तर्हि शाब्द प्रमाकरणत्वं शब्दे भवति। तर्हि शब्दत्वावच्छिन्नं भवति तत् प्रमाकरणत्वं। तच्च प्रमाकरणत्वं सकल शब्दनिष्ठम् एकमेव। सकल शब्दनिष्ठं नाम सकल वेदनिष्ठं चतुर्वेदनिष्ठम् एकमेव। अतएव अयोग्यता नास्ति। इदानीं तावत् कश्चन प्रश्नः भवति यत् भवान् एवं वदति यत्
इदानीं विशेषणवाचक पदोत्तरं या विभक्ति तस्याः विभक्तेः यः अर्थः सः अर्थः प्रकृत्यर्थतावच्छेदके अन्वेति इति भवान् वदति। तर्हि एतत् कथं स्यात्? यतो हि कश्चन नियमः अस्ति, पदार्थः पदार्थेन अन्वेति न तु पदार्थतावच्छेदके पदार्थैकदेशेन। तर्हि पदार्थः पदार्थेन अन्वेति न तु पदार्थतावच्छेदे पदार्थैकदेशेन इति नियमः विद्यते। तर्हि एतादृश नियम बलात् प्रमाणपदोत्तरं या विभक्ति तस्याः विभक्तेः यः अर्थः सः अर्थः प्रमाणपदार्थे अन्वेतुम् अर्हति, परन्तु प्रमाणपदार्थतावच्छेदके प्रमितिकरणत्वे नान्वेतुम् अर्हति। तर्हि एतादृशी समस्या। तर्हि अस्याः समस्यायाः समाधानं किं भवेत् इति प्रश्ने प्रोच्यते। भोः, वस्तुतः किं भवति यत् अत्र यः नियमः अयं प्रोच्यते यत् पदार्थः पदार्थेन अन्वेति न तु पदार्थतावच्छेदकेन, तर्हि सोऽयं नियमः सार्वत्रिकः न भवति। कुतः सार्वत्रिको न भवति? तत्र कारणमिदं यत् कदाचित् एवमपि प्रयोगः भवति, सम्पन्नो व्रीहिः। एकः व्रीहिः सम्पन्नः इति वक्तुः अभिप्रायः नास्ति, न वा एवं श्रोता अवबुध्यते, अपितु सम्पन्नो व्रीहिः इति प्रयोगः यदा क्रियते तदा व्रीहिमात्रस्य सम्पन्नता बोधनीया भवति। व्रीहिमात्रस्य सम्पन्नता बोधनीया भवति, अर्थात् व्रीहित्वावच्छिन्नस्य सम्पन्नता बोधनीया भवति। तदर्थमेव सम्पन्नो व्रीहिः इति प्रयुज्यते। अर्थात् तत्र एकत्वं व्रीह्यौ नान्वेति। यदि एकत्वं व्रीहौ अन्वीयात् तर्हि तत्र समस्या। का समस्या? तात्पर्य ज्ञानं तादृशं नास्ति। वक्तुरिच्छा तु तात्पर्यमिति प्रोच्यते, तर्हि वक्तुः इच्छा तादृश बोधनाय नास्ति। वक्ता केवलम् एकस्याः व्रीहि व्यक्तेः सम्पन्नतां बोधयितुं सम्पन्नो व्रीहिः इति वाक्यं नैव प्रयुङ्क्ते, किन्तु व्रीहित्व जात्यवच्छिन्नस्य सर्वस्यैव सम्पन्नतां बोधयितुं सम्पन्नो व्रीहिः इति वाक्यं प्रयुङ्क्ते। अवगतं वा? अतः एव तत्र व्रीहि पदोत्तरं या यदेकवचनं तस्य एकवचनस्य यः अर्थः एकत्वं, तद् एकत्वं व्रीहित्व जातौ अन्वेति न तु व्रीहौ। यतो हि व्रीहौ अन्वये तात्पर्यं नास्ति वक्तुः, अतएव व्रीहित्व जातौ तदेकत्वम् अन्वेति। तर्हि यथा सम्पन्नो व्रीहिः इत्यत्र सुविभक्तेः अर्थः एकत्वं व्रीहि पदार्थतावच्छेदके व्रीहित्वे अन्वेति, तथैव वेदाः प्रमाणम् इत्यत्रापि प्रमाणपदोत्तरं या विभक्तिः विद्यते सुविभक्तिः तस्याः विभक्तेः अर्थः यदेकत्वं तदेकत्वं प्रमाणपदार्थतावच्छेदके प्रमाणत्वे प्रमितिकरणत्वे अन्वेति। काचित् समस्या नास्ति तत्र। तदेवः न च पदार्थः पदार्थेन अन्वेति इति व्युत्पत्तिविरोधः न सम्पन्नो व्रीहिः इत्यनेक व्रीहि तात्पर्यकेपि एकवचन दर्शनेन तादृश व्युत्पत्ति संकोचस्य आवश्यकत्वात्। तदुच्यते अनेक व्रीहीणां सम्पन्नतां बोधयितुमपि सम्पन्नो व्रीहिः इति वाक्यं प्रयुज्यते। तथैव तर्हि तादृशः प्रयोगः कथं संगच्छेत?
तादृश प्रयोग संगतिस्तु केवलम् एकयैव रीत्या भवितुमर्हति। केयं रीतिः सा रीतिः इयं भवति यत् पदार्थतावच्छेदके विभक्त्यर्थस्य एकत्वस्य अन्वयः भवेत्। तर्हि पदार्थतावच्छेदके यथा संपन्नो व्रीहिः इत्यत्र एकत्वादेः सुविभक्त्यर्थस्य पदार्थस्य एक पदार्थस्य अपर पदार्थे अन्वयः भवति। तथैव अत्रापि वेदाः प्रमाणम् इत्यत्रापि प्रमाणपदोत्तरं यदेकवचनं तस्य एकवचनस्य अर्थः यदेकत्वं तदेकत्वं प्रमाणत्वे अन्वेति काचित् समस्या तत्र नास्ति। यतो हि पदार्थः पदार्थेन अन्वेति इति यः नियमः तस्य नियमस्य संकोचः करणीयः एव। तर्हि यदि तस्य नियमस्य संकोचः करणीयः तर्हि यथा तत्र तस्य नियमस्य संकोचः क्रियते तं संकोचमेव आधारीकृत्य अत्रापि तादृश नियमस्य संकोचः करणीयः। अत्रापि वेदा प्रमाणम् इत्यत्रापि प्रमाणपदोत्तरं यद् या सुविभक्तिः तस्याः सुविभक्तेः यः अर्थः एकत्वं तदेकत्वं प्रमाणत्वे अन्विया तत्र काचित् समस्या नास्ति इति अत्र प्राह। अग्रेपि कश्चन तत्र विचारः प्रवर्तते परन्तु अहमत्रैव विरामम् इच्छामि। यदि कश्चन प्रश्नः अस्ति तर्हि सः प्रश्नः समाधेयः भविष्यति। यदि केचन प्रश्नाः सन्ति ते प्रष्टव्याः। पञ्चक्षणात्मकः कालः अवशिष्टः अस्ति इदानीमपि। कश्चन प्रष्टुं वाञ्छति किमपि? आचार्य यथा द्वौ छात्रौ इति प्रयोगः भवति, द्वौ छात्राः इति प्रयोगः न भवति, किन्तु दुत्तवान् छात्रः इति प्रयोगः भवति। तत् कथम्? एषः विषयः अग्रे समायाति। अग्रे समायाति। इदानीं संक्षेपतः वदामि। यदा द्वौ छात्रौ इति प्रयुज्यते द्वौ तत्र द्वित्वपर्याप्तिः बोधनीया। अर्थात् पर्याप्ति संबंधेन द्वित्वत्वं बोध्यते। तर्हि द्वित्वं द्वौ एव पर्याप्तं। द्वित्वम् एकस्मिन् पर्याप्तं न भवति। परन्तु यदा प्रोच्यते द्वित्ववान् छात्रः तत्र द्वित्वस्य समवाय संबंधेन विद्यमानता बोध्यते। द्वित्वं गुणः अस्ति, गुणः एकस्मिन्नपि भवितुमर्हति। तर्हि द्वित्ववान् एकोऽपि छात्रः अस्ति, परन्तु एकः छात्र एकस्मिन्नेव छात्रे द्वित्वं पर्याप्ति संबंधेन न तिष्ठति। अतएव छात्रः द्वौ इति प्रयोगः न भवति। यतो हि द्वौ इति यदा प्रयुज्यते तत्र पर्याप्ति संबंधेन द्वित्वत्वं विवक्षितं। द्वित्ववान् यदा प्रोच्यते तत्र समवाय संबंधेन द्वित्वत्वं विवक्षितम्। अतएव तत्र उभयस्यापि साधुता निर्वहति, समस्या नास्ति। विरम्यते वा अत्रैव? नमो नमः। स्थापकाय च धर्मस्य सर्व